श्रीवैद्यनाथाष्टकं श्रीरामसौमित्रिजटायुवेदा षडाननादित्यकुजार्चिताया श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय भक्तप्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय प्रभूतवातादिसमस्तरोगा प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्दवग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय वाक्स्तोत्रनेत्राङ्ग्रिविहीनजन्तोः वाक्स्त्रोत्रनेत्राङ्ग्रिसुखप्रदाय कुष्ठादि सर्वोन्नतरोगहंत्रे श्रीवैद्यनाथाय नमः शिवाय वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय स्वतीर्दमृद्भस्मभृताङ्गपाजां पिशा आत्मस्वरूपाय शरीर श्रीवैद्यनाथाय नमः शिवाय श्रीनीलकण्ठाय वृषध्वजाय स्रक्कन्धभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय बालाम्बिकेश वैद्येश भवरोगहारेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम् इति श्रीवैद्यनाथाष्टकं सम्पूर्णम्